ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। श्री राधा कृष्णाभ्यां नमः। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेवः। श्रीहरिकान्ति शीतामिषति निन्दित सार्धेन्दु यत कथो न विलसितां शुभां वृन्दावने कितयामुना गाः सङ्गः राधा मुकुन्द युगलं तदहं नमामि। विनियोगोमाश श्रीमद्भागवत ख्यातमंत्र नारद ऋषि बिहति चंद्र श्री कृष्ण परमात्मा देवता ब्रह्म बीजम भक्ति शक्ति ज्ञान वैराग्य किलकम मम श्रीमद्भागवत सिद्धिरथ पाठ विनियोग ऋष्यादिनाश नार से नमः श्री ऋषि बिहति चंद्र नमः मुख्य श्री कृष्ण परमात्मा देवताय नमः। नाभो श्रीमद्भाग देवताय नमः। श्रीमद्भागवत श्रीमद्भागवत सिद्ध्यर्थ पाठक विनियोगाय नमः। शवांगे द्वादश मंत्रण हृदयनाश करंगनाश कुर्यात् अथवा दोंगिं तरंगनाश करंगनाश विद्यात्। ओं क्लां हृदय नमः। क्लीं शीर्षे स्वाहा। ओं क्लूं शिखाय वषडों क्लीं कवचाय ओं क्लूं नेत्राय वषडों क्लास्त्राय फट। ओं क्लां अंष्टाभ्यां नमः। क्लीं तर्जनेम्बां नमः। क्लूं मध्यमां नमः। क्लूं अनामिकाभ्यां नमः। क्लूं कनिष्ठिकाभ्यां नमः। कलकलतलपिष्टाभ्यां नमः। अथ ध्यानं कस्तूर्तिर्कं ललाटे पटले वक्षासन कौशुभं न साग्रे वरमुक्तितं करतले वेणुकरिगं सर्वांगे हरिचरणं शूलललितं कंठे च मुक्तावली गोप स्त्री परविजयेद गोपाल चूड़ामणि आस्ते स्वस्थः रुणिकरागरं विगलः कल्पः प्रसूनाप्लुतं वस्तुपस्तु तवीनुनादलहरिनिभां कडमनास्तविद निबद्धः निविलः निविविल शतगोपी सहस्ताभितां हस्तन्यस्ताः नता पर्वमखिलोदारं कुशवाकृतिः। ओ नमो भगवते वासुदेवः। अथ पंचमोऽध्यायः। ऋषभवाचं दायं देहो देहभाजं नीलोके कष्टानं कामनहते वीणभुजां ये तपो दिव्यं पुत्रकाहीनं सत्वं शुद्धहृद्येद्यः तस्माद्ब्रह्म सौख्यं त्वनन्तम्। मातसेवाहं द्वारमाहुमिमुक्तेः नस्तहमो द्वारं योषितां सङ्गैः सङ्गं महान्तस्ते न समचिताः न प्रशान्तं विमन्यवः सुहदं साधु ये जीवा मयि सहो मयि सेकितसौहार्दार्थजनेषु देहंभरः वार्तिकेषु गृहेषु जायाः जात्मः जरातिमत्सु ननः पीतियुक्तां गावर्धार्थश्च लोके न नूनं प्रमतः कुरुते हि विकर्मः यदीन्द्रियः यः पीतयः अपृणोति न साधु मन्ये यतात्मनो यमः सन्नपि क्लेशदः आशः पराभवस्तहं वदवूधजातुः यावन्नः जिज्ञासतः आत्मः सत्त्वम् आत्मतत्त्वम् यावत् क्रियास्तावदिदं मनो वै कर्मात्मकं येन शरीरबन्धः एवं मनं कर्मवशं प्रयुक्ते अविद्यायाः त्वन्योपदीयमानिः नेपीतेनं यावन्न मयि वासुदेविनं मुच्यते देहयोगेन तावतः यदाङ्नां पश्यत्य यथा गुहेऽहं स्वार्थे प्रमतः सहसां विपश्चितः न गतः स्मृतिविन्दतिः तत्र तापानासाद्यं मैथुन्यः न मागारमज्ञम् कुसंस्त्रियं मिथुनी भावमितं तयो मिथुः हृदयग्रन्थिमाहु अतुः गृहक्षेत्रः सुताप्तवितैर्जनस्य मोहयमहं ये ममेति निर्मदः
यदा मनोहृदयः ग्रन्थिरस्य कामानुबद्धो दृढ आसलतेन स्थितः तदा जनं सम्परिवर्तते यस्मान् मुक्तं परं यात्यतिहाय हेतुमः हंसें गुरुं मयि भक्त्यानुवृत्त्याः निवृत्तिष्णायाः द्वन्द्वः तितिक्षयाः च सर्वत्र जन्तुर्व्यसनः गमनवगत्यां जिज्ञासया तपसि निवृत्त्याः मत्कर्मः मत्कथयाः न च नित्यं मयि मध्ये वसङ्गादः न गुणकीर्तः नान्मे निर्वैरः शाम्योपशमीन पुत्राः जिहासयाः देहगेहात्मबुद्धे अध्यात्मयोगेन द्विविक्तं सेवया प्राणेन्द्रियात्महं बीजयेन सद्ग्रहं दिकः साक्षिद्वयः ब्रह्मचर्येण सस्वदः असम्प्रमादेन यमेनः नैवाचां सर्वत्र वद्वाः वैवीचक्षणेन ज्ञाने विज्ञानविराजितेन योगेन धित्योद्यमसत्त्वः युक्तं लिङ्गं व्यपोहेत् कुशलो नामाख्यमः कर्माशयं हृदयः ग्रन्थिः बन्धवः विद्यायाः साधितः साधितमप्रमतः जनेन योगेन मथोपदेशं सम्यगभ्यं पोः परमेतः योगात् पुत्राश्च शिष्याश्च निपुः गुरुत्वान्मलोककामो न मदनुग्रहार्थम् इत्थं विमन्यु नरानुशिष्याः दत्तः ज्ञानः न युजयेत् कर्मसु न कर्ममूढान् कं युजयन्मुजुर्धः लभेतं निपातन्याष्टदिशं हि गर्ते लोकं स्वयं श्रियति न नष्टदृष्टिः योऽर्थान् शमीहेतः निकामकामः अन्योन्यः वैरः सुखलेशहेतयो नरनन्तदुःखः न च न वेदं मूढं कस्तं स्वयं ततः विज्ञो निविवश्चितः अविद्यायामन्तरिः वर्तमानमः दृष्ट्वा पुनस्तं सघृणः कुबुद्धिः प्रयोजयेदुत्पथरां थगं यथान्धवं गुरुणं स्यात् स्वजनो न सह स्यातं पितां न सह स्याज्जननी न सह स्यातः देवं न तस्य स्यानः पतिश्च सह स्थानं यमोचैद्यः न समुपेतः मृत्युमः इदं शरीरं शमः दुर्विभावनं सत्त्वं हि मे हृदयं यत्र धर्मः न पृष्ठे कृतो मे यदधर्मः आराधं न तुं हि मां वृषभं बाहुरार्यः तस्माद्ध्ववन्तुः स्मृतेन जाता सर्वे महीं यांक्षमन्मुः न शनाभमः अक्लिष्टाः बुद्धयाः भरतं भजध्वं शुश्रूः शरणं तद्वरणं प्रजानां भूतेषु विरुद्धव्यं यदुदूतमां ये न सरीसृपास्तेषु सबोधनिष्ठाः ततो मनुष्यां प्रमाथास्तभिः गन्धर्वः सिद्धाः विवूढानुगाङ्गैः देवाः सुरेभ्यो मध्यप्रधानां दक्षादयो ब्रह्मसूतास्तु वेतेषामः
भवं परं सूतः द्विरिञ्ज्वावीर्यं सह न मतपरोऽहं द्विजदेवदेवः न ब्राह्मणैस्तुल्यैः भूतमन्यतः न पश्यामि विप्रां किमतं परन्तु यस्मिन्निभिः प्रहतुः यद्दहयाहमहं पश्यामि कामं न तथाग्निहोत्रे गीतां तनुरुशति मे पुराणी दिनेह सत्वं परमं पवित्रं समोदमः सत्यमनुग्रहश्च तपस्तितिक्षानुभवश्च यत्र मतोः प्यानन्तात् परतः परस्मातः न स्वर्गाः पवर्गाधिपतिनः किञ्चित् येषां किमुः स्यादितरेण तेषामकिञ्जहनानां मयि न भक्तिभाजामः सर्वाणि बद्धिस्न्यतयः तयः भवद्भिश्चाराणि भूतानि सुतः दुभ्रं ध्रुवाणि न सम्भवितव्यानि पदे पदे वो विविक्तः दृग्भिस्तः दुहार्हणं मे न मनोवचोः दिक्कं न रणोहि तस्य साक्षात्कृतं मे परिवनं हि विना पुमाणं येन महाविमोहातः कृतान्तपाषान्नः विमुक्तुमीशेतः शिशुवाच एव मनुषास्यात्मज्ञानः न स्वयं मनुशिष्टानपि न लोकानुशासनार्थमहानुभावः परमाशुहृतान् भागवः न वाह निशाभापदेशः उपशमः शीलाः नामुः परतः कर्मणः महामुनीनां भक्तिज्ञानः वैराग्यः लक्षणं परमहंस्यः न धर्ममुपशिक्षमाणः न स्वतनः यशतः ज्येष्ठां परमभागवतं भगवज्जः न पारायणं भरतं धारणीपालः नयाभीषिच्यं स्वयं धवणः एवूर्वनिरितः शरीरः मात्रपरिग्रहम् उन्मतः इवं गगनः परिधानं प्रकीर्णं केशम् आत्मन्यारोपिता हवनियो ब्रह्मावर्तात् प्रव्राजः नरजडान्धः मूकबधी नरः पिशाचोन्मादकः न वदवः धूतवेषो विभाष्ममानोऽपि जनानां न गृहीतमनमौनव्रतः न स्तूष्णीं बहुवः तत्र पुरः ग्रामाकरखेटः न वाटकर्व नटशिबिरः व्रजः घोषशार्थः गिरिः नवनाश्रमः न दिस्वः वनुपहथ न पतः मवहनी चरापः सदैः न परिभूयमानं मक्षिकाभिरिवः न वनः गजस्तः जनतः न ताडनावहमिह नष्टिवनः ग्रावः शः क्रुद्रजः न प्रचीप्रपूतिवातः दुरुक्तैस्तः न दविगणः यन्निवात्संस्थानः एतस्मिन् देहोपलक्षणे न सदपदेपदेशः उभः याहानुभवः स्वरूपेण स्वमाहिमावस्था निनाशः न मारोपितां पितामहः न मोऽभिमानः नत्वा आदविखण्डी न तमानः न पृथिवीमेकचरः परिभ्रभ्रामः अतिः सुकुमारः मारकरः चर नूरस्थलः विपुलः नवांशगलः
वदनाद्यः वायवविन्यासः न प्रकृतिसुन्दरश्वः भावहासः न सुमुखो सुनवलं नवननीनः लीनः दलाय न मानः शिशिरः तारारुणायतः नयनः रुचिरं सादृशा शुभगः कपोलः कर्णकण्ठनाशुः विगुढस्मि तव मदः तवदनः मनोत्सव सवीनः पुरवन्नितानां मनशिषु कुसुमशराशनः मुपहदधानं परागवलम्बः वलम्बः मानकुटिलः जटिलः न कपिसकेशः भुरिः न भारो बधूतः मलिननिजः न शरङ्रेणः प्रग्रहः गृहीतः इवादृश्यतः यहि वा वंश भगवान् लोकमिमं योगस्यादः प्रतीपमिवाच क्षणस्तः प्रतिक्रिया कर्म विभत्सितः मितिं व्रतः माजर मा न जगरः नमस्थितं शरणं शयानः इवाश्नाति निपीवति खादत्यवमिहति हृदति स्म विष्टमानम् उचरितम् आदिग्धो दिशः तस्यंह यः पुरीशः शूरभिः नैसे गन्धवास्युस्तं दिशं दशयोजनः समन्ताद् सुरविचकारेवं गोमृगः काकचर्ययः न व्रजस्तिष्ठन्नाशिनं शयनः काकमृगः गोचरितः पिबति खादन्त्यवमेहति न स्मयति नानायोगचर्याचरणो भगवान् कैवल्यः न प्रतिरिषं न भूविरति परमः महानन्दानुभवम् आत्मानं सर्वेषां भूतानात्मभूते भगवति वासुदेवः आत्मनो व्यः वधानानन्तरोदरः न भावेन सिद्धा समस्तार्थः परिपूर्णो योगेश्वर्याणि विहाय शमः नो जवान्तर्धानः परकायं प्रवेशः दुराग्रहणादिनिः यदीक्षः योगयूपः गतानि नरंसनांजशाः निपहितेनाभ्यं नन्दतः इति श्रीमद्भागवते परमहंस संहितायां 55 स्कन्धे ऋषभ देवानुचरिते पंचमोऽध्यायः तत्सत् श्रीकृष्ण गोविंद हरे मुरारी नाथ नारायण वासुदेव। ओम जय जय श्री कृष्ण गोविंद हरि मुरारी नाथ नारायण वासुदेव।